कहा गया है, जहाँ स्वास्थ्य है वहाँ लक्ष्मी स्वयं स्थिर होती हैं, और जहाँ धन्वंतरि का नाम गूंजता है वहाँ दुर्भाग्य टिक नहीं सकता। आज आप सुनने जा रहे हैं भगवान धन्वंतरि का वह पवित्र स्तोत्र, जिसके श्लोकों में छिपा है रोग से मुक्ति का वरदान और धन, आयु व समृद्धि का संकल्प। जो इसे नित्य श्रद्धा से सुनता है उसके घर से अभाव, रोग और कष्ट तीनों सदा के लिए दूर हो जाते हैं। नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसे भयान् हंसे सदा भक्त प्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बर विभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तुते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तुते। रोगमुक्तं कुरुष्वाशु मम देहे सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसे भयान् हंसे सदा भक्त प्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बर विभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तुते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तुते। रोगमुक्तं कुरुष्वाशु मम देहे सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसे भयान् हंसे सदा भक्त प्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बर विभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तुते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं
सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते। रोगमुक्तं कुरुष्वाशु मम देहे सुमङ्गलं। शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे। दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह। मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं। धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो। रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक। अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो। पीताम्बरविभूषो त्वं लोकानां हितकारकः। वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते। रोगमुक्तं कुरुष्वाशु मम देहे सुमङ्गलं। शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे। दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह। मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं। धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो। रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक। अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो। पीताम्बरविभूषो त्वं लोकानां हितकारकः। वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते। रोगमुक्तं कुरुष्वाशु मम देहे सुमङ्गलं। शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे। दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह। मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं। धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु
रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक। अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः। वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते। रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक। अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः। वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते। रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय। शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं। त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान्। यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते। त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम्। इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं। नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक। अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः। वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते। आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः। त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते। रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय।
शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं
लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरी नमोऽस्तु ते आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः
न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यं नमो भगवन् देव धन्वन्तरि जगद्गुरो रोगान् हंसि भयान् हंसि सदा भक्तप्रपालक अमृतं कलशे धृत्वा शङ्खचक्रधरः प्रभो पीताम्बरविभूषो त्वं लोकानां हितकारकः वासुदेवं सदा शान्तं सुरासुरनमस्कृतं त्रैलोक्यं रक्षसे नित्यं धन्वन्तरि नमोऽस्तु ते आयुर्वेदं प्रबोध्यं त्वं भेषजं लोकपावनं सर्वरोगहरं दिव्यं प्रकाशयसि मे मनः त्वं वैद्येशो जगन्नाथो भीषक् विष्णु नमोऽस्तु ते रोगमुक्तं कुरुष्वाशु मम देहि सुमङ्गलं शान्तिं देहि मनुस्माकम् आरोग्यं च प्रदाय मे दीर्घायुष्यं सुसौभाग्यं देहि त्वं कमलालय शङ्खपद्मधरं देवं कनकाभं सुदर्शनं स्मराम्यहं सदा नित्यं भक्तानां दीनवात्सलं त्वं मे हृदि सदा तिष्ठ करुणामृतविग्रह मम रोगान् विनाशाय भव औषधिरूपवान् यः पठेत् श्रद्धया नित्यं शुद्धचित्तोऽति निर्मलः न स रोगैः पीड्यते कदाचित् सुखं दीर्घं समश्नुते त्वमेव मे गतिः शाश्वत त्वमेव मे परायणं धन्वन्तरिं नमस्यामि भक्तान्यं नैव मे गुरुम् इदं स्तोत्रं पठेद्यस्तु रोजं भक्त्या समाहितः आरोग्यं लभते शीघ्रं दीर्घायुः पुत्रसौख्यम्